ओम श्री हनुमते नमः। षोडशः सर्गः। सुन्दरकाण्डस्य। सीतायाः शीलं सौन्दर्यं च मनसा प्रशस्य तां दुःखमग्नां निरीक्ष्य तदर्थं हनुमतोऽपि शोकः। प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरोऽभवत्। स मुहूर्तमिव ध्यात्वा बाष्पपर्याकुलक्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः। मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीता हि दुःखार्ता कालो हि दुरतिक्रमः। रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे। तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयमसि तीक्ष्णा। तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत्। अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः। विराधश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः। चतुर्दशसहस्राणि रक्षसां भीमकर्मणां निहतानि जनस्थाने शरैरग्निशिखोपमैः। खरश्च निहतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मना। ऐश्वर्यं वानराणाञ्च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकविश्रुतः। सागरश्च मया क्रान्तः श्रीमान्नदनदीपतिः अस्या हेतुर्विशालाक्षाः पुरी चेयं निरीक्षिता। यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः। राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम्। इयं सा धर्मशीलस्य जनकस्य महात्मनः सुता मैथिलराजस्य सीता भर्तृदृढव्रता। उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः कीर्णाशुभैः केदारपांशुभिः। विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी। धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भार्या राक्षसी वशमागता। सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा कष्टानि प्रविष्टा निर्जनं वनं। सन्तुष्टा फलमूलेन भर्तृशुश्रूषणा परा या परां भजते प्रीतिं वनेऽपि भवने यथा। सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी सहते यातनमेता मनर्था नाम भागिनी। इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः रावणेन प्रमथितां प्रपामिव पिपासितः। अस्या नूनं पुनर्लाभात् राघवः प्रीतिमेष्यति। राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेदिनीं कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणी। नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनं राममेवानुपश्यति। भर्ता नाम परं नार्याः शोभनं भूषणादपि एषा हि रहिता तेन शोभनार्हा न शोभते। दुष्करं कुरुते रामो हीनो यदनया प्रभुः
धारयत्यात्मनो देहं न दुःखेनावसीदति इमामसितकेशान्तां शतपत्रिनिवेक्षणां सुखार्हां दुःखितां ज्ञात्वा ममापि व्यथितं मनः क्षितिक्षमा पुष्करसन्निवेक्षणा या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विक्रीयते क्षणाभिः संरक्षते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परया निपीड्यमाना सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं मयि जनयन्त शोकाः हिमव्यपायेन च शीतरश्मिरभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थं कपिरन्वेक्ष्य सीतेयमित्येव तु जातबुद्धिः संसृत्य तस्मिन् निशसादवृक्षे बलिहरीणां वृषभस्तरस्वी इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे षोडशः सर्गः। जय श्री राम।